श्रीशिवस्तोत्रगलि पशुपति अष्टकम् ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुं मृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात्स्तुतमरुगणैर्व्याघ्रकृत्तिं वसानाम् विश्वाद्यं विश्वबीजं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं पशुपतिं द्युपतिं धरणीपतिं भुजगलोकपतिं च सतीपतिं प्रणतभक्तजनार्तिहरं परम् भजतरे रेमनुजा गिरिजापतिं न जनको जननी न च सोदरो न तनयो न च भूरिबलं कुलम् अवतिकोऽपि न कालवशङ्गतं भजरे मनुजागिरिजापतिं मुरजडिण्डिमवाद्यविलक्षणं मधुरपञ्चमनादविशारदं प्रमथभूतगणैरपि सेवितं भज रे मनुजागिरिजापतिं शरणदं सुखदं शरान्वितं शिव शिवेति शिवेति नतं ऋणावरुणालयं भजरे मनुजा गिरिजापतिं नरशिरोरचितं मणिकुण्डलं भुजगहारमुदं वृषभध्वजं चितिरजोधवळीकृतविग्रहं भजरे मखविनाशकरं शशिशेखरं सततमध्वरभाजिफलप्रदं प्रलयदग्धसुरासुरमानवं भज रे मनुजा मदमपास्यचिरं हृदि संस्थितं जगदुदीक्षसमीपभयाकुलम् जगदुदीक्षसमीपभयाकुलं भजरे मनुजा गिरिजापतिम् हरिविरञ्चि यमजनेशधनेशमस्कृतम् यमजनेशधनेशमस्कृतं त्रिनयनं भुवनत्रितप्याधिपं भजरे मनुजा गिरिजापतिं पशुपतेरिदमष्ठकमद्भुतं विरचितं पृथिवीपतिसूरिणा पठति संशृणुते मनुजः सदा शिवपुरीं वसते लभते मुदम् इति श्रीपृथिवीपतिसूरिविरचितं श्रीपशुपत्यष्टकम्